हरि ओम्। नवरात्रिपर्वणः विशेषतः देव्याः विविधरूपाणि खलु, परन्तु अद्य अहं भवन्तं निसर्गमातुः विविधरूपाणि दर्शयन्ती अस्मि। अत्र पश्यन्तु, वल्लर्याः हरितता भिन्ना, तृणस्य हरितता भिन्ना, जपाकुसुमस्य हरितता भिन्ना, तत्र गुल्मोहरवृक्षः अस्ति तस्य हरितता भिन्ना, अशोकवृक्षस्य हरितता भिन्ना, अत्र चन्दनवृक्षः अस्ति तस्य हरितता भिन्ना, अत्र क्रिस्मस् वृक्षः अस्ति तस्य हरितता भिन्ना, मम समीपे अत्र जपाकुसुममस्ति तस्य हरितता भिन्ना। निसर्गमाता अस्मान् विविधप्रकारैः तोषयति। अस्माकं दायित्वं कर्तव्यम् अस्ति यत् अस्याः विविधतायाः संरक्षणं संवर्धनम् अस्माभिः वृक्षारोपणकार्यक्रमैः करणीयम्। अस्तु, धन्यवादः। पुनर्मिलामः। नवरात्रिपर्वणः शुभाशयाः। हरि ओम्। नवरात्रि